केचन वाक्यानि वदन्ति। प्रथमं तु भगवन्तं प्रार्थ्य आरभामहे। ॐ श्रीगुरुभ्यो नमः। हरिः ॐ। ॐ महागणपतये नमः। सरस्वत्यै नमः। परमात्मने नमः। सर्वेभ्यो नमः। आल्बनी संस्कृत केन्द्रस्य 2024 संवत्सरे बालवर्ग वार्षिक दिनोत्सव उत्सवे संदर्भे भवद्भ्यः स्वागतम्। आल्बनी केन्द्रं तु अमेरिका संस्कृत भारत्याः एकं शाखा अस्ति। एतत् केन्द्रं श्री विद्याशंकर महोदयेन 19 वर्षात् पूर्वम् आरम्भितं। ततः श्री रामनाथ महोदयः अपि केन्द्रीयकार्यान् प्रचलनार्थं साहाय्यं कृतवान्। द्वौ अपि मिलित्वा संस्कृत बालवर्गान् प्रारम्भितवन्तौ। ताभ्याम् अनेके धन्यवादाः। करघोषं दद्मः। तदा 9 अथवा 10 छात्रान् आसन्। तेषु केचन छात्राः अधुना अपि पठन्तः सन्ति। तत्तु श्लाघनीयः विषयः। करघोषं कुर्यामः। अनेके नूतन छात्राः बालवर्गाय पञ्जीकरणं कृत्वा पठन्तः सन्ति। इदानीम् अस्माकं केन्द्रे न्यूनातिन्यूनं 25 छात्राः सन्ति इति मन्यामहे। एतत्तु संस्कृति विषये छात्राणां च मातापितॄणां श्रद्धां सूचयति। तदपि प्रशंसनीयः विषयः। करघोषं कुर्यामः। ते एव छात्राः अस्मिन् दिने अनेके प्रदर्शनानि श्लोक, गीत, नाटक, कथा रूपेण कुर्वन्ति। ते सर्वे अपि बहु श्रद्धया तेषां जीवने अवकाशं दत्वा एतत् वार्षिक दिनोत्सवार्थे अभ्यासितवन्तः। तानि प्रदर्शनानि अस्मान् आनन्दे क्लेदयन्ति इति मन्यामहे। आगच्छन्तु, कार्यक्रमे प्रवेशयामः। नमस्कार to all. Warm welcome to all of you on this occasion of Balavarga's 2024 Varshika annual day function. So, Albany Samskrita Kendra was started around 9 to 10 years back by Vidyashankara Mahodaya, and afterwards Ramnath Mahodaya also helped in this Kendram's Kendra, and they both together they started this Balavarga, that is the class for the young students. So that time there were only 9 to 10 students were there, and also because of this effort, this is happening. So we give a big applause to them. So that time only 9 to 10 students were there. I think can you raise your hands who started very early in that class? Students, and still they are continuing. Atra So Tarak, Rohan, Naveen, Samya, Diksha, Diksha, Riya, yeah. Surabhi. Surabhi, Diksha. So Sahana api. So see, you can see so many students still they are continuing. they are continuing. It is so their- amazing. Right, nine years or so of Sanskritam education. Thank you.
So we give a big hand to them. And after that, some new students started. So you can see within a year, they have picked up this all the shlokas, everything you can see, they can tell in the stories, everything in Samskrita. It is amazing. So you can see, we can give a big hand to them. So now, together we have around 25 students in Samskrita Kendra. It is amazing. And then today they have put so much effort. So they left their like fun activities, and it's like swimming or other plays or everything. They left and then they put together so much effort. They have been practicing for many weeks or days. So we have to give a big hand to them. So they will show their Samskrita knowledge in the form of shloka, Gita, and also the skit and also many stories. So please stay towards the end and enjoy. Please let us enjoy this program now. So welcome to all of you again. Please stay until the end of this program. Dhanyavadaha sarvebhyah. नामी रोहित रुचिर युवान च मिलित्वा प्रस्तुवन्ति. Namaste. First we begin with shlokas. Deepan, Neeraj, Hiranmay, Spatika, Avyan, Arav, Monvita, Nami, Rohit, Ruchir and Yuvan from Srinija Mahodaya's class will chant. वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा सरस्वती नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुर्साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः. पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्. संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम्. संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम्. संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानम् आहुतं मन्ये वन्दे संस्कृतमातरम्. हिन्दुधर्मं समाजं च पवित्रां संस्कृतिं तथा संरक्षणनुकुर्याम विश्वं शान्ति समन्वितम्. कराग्रे वसते लक्ष्मीः करमध्ये सरस्वती करमूले स्थिता गौरी प्रभाते करदर्शनम्. अन्नपूर्णे सदा पूर्णे शङ्करप्राणवल्लभे ज्ञानवैराग्यसिद्ध्यर्थं भिक्षां देहि च पार्वती. माता च पार्वती देवी पिता देवो महेश्वरः बान्धवा शिवभक्ताश्च स्वदेशो भुवनत्रयम्. शुभं करोति कल्याणम् आरोग्यं धनसम्पदः शत्रुबुद्धिविनाशाय दीपज्योतिर्नमोऽस्तुते. रामं स्कन्दं हनुमन्तं वैनतेयं वृकोदरम् शयने स्मरे नित्यं दुःस्वप्नस्तस्य नश्यति. आकाशात् पतितं तोयं यथा गच्छति सागरम्. सर्वदेव नमस्कारः श्रीकेशवं प्रति गच्छति. आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया. पादं स्वब्रह्मचारिभिः पादं कालक्रमेण च. उद्यमं साहसं धैर्यं बुद्धिः शक्तिः पराक्रमः.
आचार्याः समीचीनतया श्लोकान् उक्तवन्तः। करघोषम् आवश्यकम्। Students beautifully recited the shlokas. Let's give them a round of applause. अग्रिमे शोभा महोदयायाः वर्गात् छात्राः नवीन, दीक्षा, सुरभि, साम्या, रोहन च मिलित्वा श्लोकान् प्रस्तुवन्ति। सत्यं ब्रूयात् प्रियं ब्रूयात् न ब्रूयात् सत्यमप्रियं प्रियं च नामृतं ब्रूयात् एष धर्मः सनातनः अन्नदानं परं दानं विद्यादानं अतः परम् अन्नेन क्षणिका तृप्तिः यावत् जीवं च विद्यया जलबिन्दुनिपातेन क्रमशः पूर्यते घटः स हेतु सर्वविद्यानां धर्मस्य च धनस्य च यथा चित्तं तथा वाचो यथा वाचस्तथा क्रियाः चित्ते वाचिक् क्रियायां च महतामेकरूपता अयं निजः परो वेत्ति गणनां लघुचेतसाम् उदारचरितानां तु वसुधैव कुटुम्बकम् छायाम् अन्यस्य कुर्वन्ति तिष्ठन्ति स्वयमातपे फलान्यपि परार्थाय वृक्षा सत्पुरुषा इव शत्रावपि उचितं कार्यम् आतिथ्यं गृहमागते चेतुः पार्श्वगतां छायां नोपसंहरते द्रुमः वृथा वृष्टिः समुद्रेषु वृथा तृप्तस्य भोजनं वृथा दानं समर्थस्य वृथा दीपो दिवापि च परोपकाराय फलन्ति वृक्षाः परोपकाराय वहन्ति नद्यः परोपकाराय दुहन्ति गावः परोपकाराय इदं शरीरं हस्तस्य भूषणं दानं सत्यं कण्ठस्य भूषणं श्रोत्रस्य भूषणं शास्त्रं भूषणैः किं प्रयोजनम् अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्याय शोभलं रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः आलस्यं हि मनुष्याणां शरीरस्थो महारिपुः नास्तुध्यमसमो बन्धुः कृत्वायं नावसीदति उद्यमेन हि सिद्ध्यन्ति कार्याणि न मनोरथैः न हि सुप्तस्य सिंहस्य प्रविशन्ति मुखे मृगाः नरस्याभरणं रूपं रूपस्याभरणं गुणः गुणस्याभरणं ज्ञानं ज्ञानस्याभरणं क्षमा बुद्धिर्बलं यशोधैर्यं निर्भयत्वमरोगता अजाड्यं वाक्पटुत्वं च हनुमत्स्मरणात् भवेत्। ते अपि सम्यक् रीत्या उक्तवन्तः। करघोषम् आवश्यकम्। They also chanted beautifully. Please give them a round of applause. इदानीं ज्योतिमहोदयायाः वर्गात् छात्राः श्रेयान् सुमेधा दिदीप्या हंसिनी प्रणव गिरीश च संक्षेपरामायणात् केचन श्लोकान् मिलित्वा उद्गायन्ति. Now Shreyan, Sumedha, Didipya, Hamsini, Pranav and Girish from Jyoti Mahodaya's class will chant some slokas from the Sankshripa Ramayana. तपस्वाध्याय निरतं तपस्वी वाग्विदम्बरं नारदं परिप्रच्छ वाल्मीकिमुनिपुङ्गवं कोनस्मिं सम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च सत्यवाक्यो दृढव्रतः चारित्रेण च को युक्तः सर्वभूतेषु को हितः विद्वान् काका समत्रश्च कश्चैकप्रियदर्शनः आत्मवान् को च तत्क्रोधः धृतिमान् को न सूयकः
कस्य बिभ्यति देवास्य चातरोषस्य समृगे एतदिच्छाम्यहं श्रोतुं परं कौतूहलं हि मे मा शेत्वं समर्थोऽसि ज्ञातुमेवं विदं नरं श्रुत्वा चैतन्यलोकज्ञः पाणे नारदो वचः श्रूयतामिति चामन्त्र्या प्रहृष्टो व्याख्यमद्भवीत्। नमश्चैव ये त्वया कीर्तिता गुणाः मुनिवक्ष्याम्यहं भूत्वा त्रैलोक्यश्वेताम्बरः इक्ष्वाकुवंशप्रभुवः रामो नाम जनाश्रितः क्रियतात्ममहावीर्यः ऋतिमान् वशी बुद्धिमान् नीतिमान् वाग्मी श्रीमान् शत्रुनिबर्हणः विपुलांसु महाबाहुः खम्बु महाहन्ति। महोरस्को महेश्वासः गूर्जतुररिन्दमः आजानुबाहुः सुशिराः सुललाटः सुविक्रमः समविभक्ताङ्गः स्निग्धवर्णप्रदापवान् पीनवक्षा विशालाक्षः लक्ष्मीवान् शुभनक्षणः धर्मज्ञः सत्यसन्धश्च प्रजानां चाहिते रतः यशस्वी ज्ञानसम्पन्नः शुचिर्वस्य समाधिमान्। प्रजापतिः श्रीमान् यातर्पुंशूदनः रक्षिता जीवलोकस्य धर्मस्य परिरक्षिता रक्षिता स्वस्य धर्मस्य स्वजनस्य च रक्षिता वेदाङ्गतत्त्वज्ञो धनुर्वेदे च निष्ठिता सर्वशास्त्रार्थतत्त्वज्ञः स्मृतिमानवान् सर्वलोकप्रियः साधुः अधनात्मा विचक्षणः सर्वदाभिगतः सद्भिः समुद्र इव सिन्धुभिः आर्यः सर्वसमश्चैव सदैव प्रियदर्शनः स च सर्वगुणोपेतः कौसल्यानन्दवर्धनः समुद्र इव गाम्भीर्ये धैर्येण हिमवानिव विष्णुना सदृशो वीर्ये सोमवत्प्रियदर्शनः कालाग्निसदृशक्रोधे क्षमया पृथिवी समः। संक्षेप रामायणे उपशतश्लोकाः सन्ति। श्री वाल्मीकिः मुनिः एव तस्य रामायणकाव्यात् उपशतश्लोकान् सञ्चित्वा संक्षेप रामायणं लिखितवान्। तेषु छात्राः अष्टादश श्लोकान् सुन्दरतया उक्तवन्तः। करघोषं कृपया। Which Sri Valmiki Munihi specifically selected from his original Ramayana Kavyam. Students recited the first 18 of those slokas beautifully. Applause, please. इदानीं ज्योतिमहोदयायाः वर्गात् कानिचन गीतानि शृणुमः। प्रथमं तु गिरीशः गणेशदेवस्य उपरि एकं गीतं गायति।
अखिलदेवपूजितं भोगशाली भावितं योगशायि सेवितं भोगिशाली भावितं भोगशायि सेवितं रागद्वेषादिरहितरमणीय हृदयमुदितं श्रीगुरुगुहसन्मुदितं चिन्मालकमलस्थितं रागद्वेषादिरहितरमणीय हृदयमुदितं श्रीगुरुगुहसन्मुदितं चिन्मालकमलस्थितं श्रीगणनाथं भज रे। सुन्दरतया गीतवान् करघोषं कृपया। ततः परं मैत्रीं भजत इति गीतम् एतत्तु अतीव प्रसिद्धम् अपि च तत् श्री चन्द्रशेखरेन्द्र सरस्वती महास्वामिना रचितं छात्राः दीपन नीरज हिरण्मयी स्फटिका अज्ञान आरव मोन्विता नानी रोहित रुचिर युवान हंसिनी च मिलित्वा गायन्ति। Now let's hear some deepams from students from Jyoti Mahodaya's class. Girish has beautifully sung a Sanskritam song on Lord Ganesha. Following that, we will listen to the famous Sanskritam song Maitreem Bhajata, composed by Sri Chandrasekharendra Saraswati Mahaswaminah. Deepan, Neeraj, Hiranmayi, Spatika, Agyan, Arav, Mondita, Nani, Rohit, Ruchir, Yuvan, and Hansini will sing this song. Maitreem Bhajata Akhilakchetri Maitreem Bhajata Akhilakchetri Atmavadeva Paranapi Pashyata Atmavadeva Paranapi Pashyata Yuddham
हिरण्मयी स्फटिका अव्यान आरव मोर्विता नामी रोहित रुचिर युवान गिरीश हंसनी च सुंदरतया गीतवन्तः कृपया इतोपि गीतानि पठन्तु गायन्तु चेति प्रार्थयामहे करघोषं दद्मः दीपन नीरज हिरण्मयी स्फटिका अव्यान आरव मोर्विता नामी रोहित रुचिर युवान गिरीश हमसनी and Hamsini sang beautifully. We pray that you continue to learn and sing more Sanskritam songs. Let's give a big round of applause. अधुना किञ्चित् प्रदर्शनविधिं परिवर्तयामः. सतीशः महोदयस्य वर्गात् रिया एकां कथां वर्णयति. Now let's turn the mode of presentation a bit. Riya from Satish Mahodaya's class will narrate a story in Sanskritam. सर्वेभ्यो नमः. इदानीम् अहम् एकां कथां प्रदर्शयामि च वर्णयामि. कथायाः नाम चतुरः गणेशः. शिवः कैलासपर्वते वसति. तस्य पत्नी पार्वती. शिवस्य पुत्रो गणेशः षण्मुखः च. एकदा नारदः कैलासपर्वतम् आगच्छति. शिवाय एकम् अपूर्वं फलं ददाति. शिवः चिन्तयति मम पुत्रौ परन्तु एकमेव फलमस्ति, किं करोमि इति. अन्ते सः एकां परीक्षां करोति. पुत्रो आह्वयति वदति च. अधुना एका स्पर्धा भवति. यः अस्य लोकस्य प्रदक्षिणाम् आदौ समापयति तस्मै एतत् अपूर्वं फलं ददामि इति. सन्तुष्टः सुब्रह्मण्यः स्वस्य वाहनं मयूरम् आरोहति. लोकस्य प्रदक्षिणार्थं गच्छति. किन्तु गणेशः स्थूलः बालः. तस्य वाहनं मूषिकः. सः अन्ते लघुप्राणी मूषिकः मन्दं चलति. गणेशः क्षणं चिन्तयति. जनकं पृच्छति च. जनक, लोकात् श्रेष्ठतरः कः इति. शिवः वदति, माता पिता च. तदा सन्तुष्टः गणेशः माता पितृप्रदक्षिणम् एव लोकप्रदक्षिणामिति पालयति. प्रदक्षिणं करोति. शिवः चतुराय गणेशाय एव फलं ददाति इति अन्तम्. नीतिः. कार्यात् पूर्वं चिन्तयित्वा कार्यं करोतु. धन्यवादः. सर्वे एतां कथां श्रुतवन्तः सन्ति, प्रायशः भवतां मातृभाषायाम्. अद्य रिया तां कथां संस्कृते समीचीनतया वर्णितवती. उत्तमं प्रदर्शनं. करघोषम् आवश्यकम्. Everyone probably has heard their story, likely in their respective mother tongue. Today, Riya has beautifully narrated that story in Sanskritam. Great presentation. Please give her another round of applause. इदानीं पुनः ज्योतिमहोदयायाः वर्गात् कानिचन गीतानि शृणुमः. सुमेधा कृत्वा नवदृढसङ्कल्पम् इति गीतं गायति. ततः परं प्रणवः ज्योतिरुदेति नाम गीतं गायति. Now we will again hear some geetams from students from Jyoti Mahodaya's class. Sumedha will sing a Sanskritam song called Kritva Navadada Sankalpa. Then Pranav will sing a Sanskritam song called Jyotirudeti. कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं कृत्वा नव
सन्देशं घटयामो नवसङ्घटनं रचयामो नवमितिहासं घटयामो नवसङ्घटनं रचयामो नवमितिहासं कृत्वा नवदृढसङ्कल्पम् नवमन्वन्तरशिल्पिनः राष्ट्रसंहतिकाक्षिणः नवमन्वन्तरशिल्पिनः राष्ट्रसंहतिकाक्षिणः त्यागदनकार्यकरताः कृतिनिपुणा वयमनिषन्नाः त्यागदनकार्यकरताः कृतिनिपुणा वयमनिषन्नाः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं कृत्वा नवदृढसङ्कल्पं भेदभावनां निराशयन्तः दरिद्रान् समुद्धरन्तः भेदभावनां निराशयन्तः दरिद्रान् समुद्धरन्तः दुःखविपत्तान् समाससन्तः कृतिसङ्कल्पान् सदा स्मरन्तः दुःखविपत्तान् समाससन्तः कृतिसङ्कल्पान् सदा स्मरन्तः कृत्वा नवदृढसङ्कल्पम् प्रगतिपथान् हि विचारेण परम्परां संरक्षेम प्रगतिपथान् हि विचारेण परम्परां संरक्षेम समत्साहिनो निरुद्वेगिनो नित्यनिरन्तरगतिशीलाः समत्साहिनो निरुद्वेगिनो नित्यनिरन्तरगतिशीलाः कृत्वा नवदृढसङ्कल्पं वितरन्तो नवसन्देशं घटयामो नवसङ्घटनं रचयामो नवमितिहासं कृत्वा नवदृढसङ्कल्पम् ज्योतिर्देति ज्योतिर्देति नवयुग ज्योतिर्देति जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी ज्योतिर्देति ज्योतिर्देति नवयुग ज्योतिर्देति जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी भारत जननी हृदय समुद्गत सत्य सनातन ज्योतिः भासुरचरिता पुनरचनातं समुदित मंगल ज्योतिः ज्योतिरुदेति ज्योतिरुदेति नवयुग ज्योतिरुदेति जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी जागरयितुमिह सुप्तसमाजं लोकयितुं नवमार्गं पूर्वजवाञ्छामखिलामखिलात् साधयितुं समुपैति ज्योतिरुदेति ज्योतिरुदेति नवयुग ज्योतिरुदेति जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी ज्योतिरुदेति ज्योतिरुदेति नूतनदर्शित प्रथमा जयदितमेति समुज्ज्वल ज्योतिः प्रकरण्येयं निजमनिजदयात् अनुपम वृद्धिमुपैति ज्योतिरुदेति ज्योतिरुदेति नवयुग ज्योतिरुदेति जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी जगदिदमखिलं पुरतो नेत्रम् अभिनवलोकहितैषी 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 सुमेधा प्रणवः च सुन्दरतया गीतवन्तौ पुनः भवन्तौ
इतोपि संस्कृते गायन्ताम् करघोषं कृपया Sumedha and Pranav both sang beautifully. Again, both of you must continue singing and continue singing in Sanskritam. Big round of applause, please. अग्रे सतीशः महोदयस्य वर्गात् विविक्ता एकां कथां वर्णयति. Next, Vivikta from Satish Mahodaya's class will narrate a story in Sanskrit. सर्वेभ्यो नमः. अहम् एकां कथां प्रदर्शयामि च वर्णयामि. कथायाः नाम शबर्याः सेवा. शबरी बिल्लकुलिया सा वने निवसति. मुनीनां सेवां करोति. सा प्रतिदिनं प्रातः शीघ्रम् उत्तिष्ठति. काष्ठानां सङ्ग्रहं करोति. कुटीराणां पुरतः स्थापयति. सूर्योदयात् पूर्वं मार्गान् सम्मार्जयति. शिलाखण्डान् अपनयति च. एतादृशीं सेवां का करोति इति कोऽपि न जानाति. सर्वे आश्चर्यम् अनुभवन्ति. एकदा मतङ्गमहर्षिः रहसि स्थित्वा तस्याः सेवां पश्यति. सन्तुष्टः भवति. तस्याः समीपं गच्छति. आशीर्वादं करोति. तस्याः वासाय पर्णकुटीं व्यवस्थापयति. ता सीताराममन्त्रम् उपदिशति. कालः गच्छति. शबरी वृद्धा भवति. श्रीरामः तत् अरण्यम् आगच्छति. शबरी बदरफलानि अर्पयति. रामः तानि खादति. सन्तुष्टः भवति. चिरञ्जीव इति आशीर्वादं करोति. कथा सम्पूर्णा. शबर्याः भक्तिः तु उत्तमा. वयमपि शबरीव भगवन्तं प्रार्थयामहे. विविक्ते भवती अति सम्यक् शबर्याः कथां वर्णितवती. करघोषम् आवश्यकम्. Shabari's bhakti is of the ultimate kind. Just like Shabari, let's also pray to Bhagavan with the same intensity. Vivikte, you narrated Shabari's story beautifully. Big round of applause, please. तस्याः गायनं चलनचित्रमुद्रणं कृतवती. तदेव इदानीं पश्यामः. ततः परं श्रेयान् सुरससुबोधा इति गीतं गायति. Students would like to sing even more geetams. Didipya from Jyoti Mahodaya's class will sing a Sanskritam song by the name of Rashtra Sevana. Didipya also learned Sanskritam from a long distance outside Albany. She also recorded her singing as a video. Let's watch that first. Then Shreyan will sing Surasa Subodha Sanskritam song. संस्कृताय कार्यकरणं नित्यजीवनभागभूतं राष्ट्रसेवनकार्यमेतत् देवपूजनकार्यमेव संस्कृताय हि कार्यकरणं नित्यजीवनभागभूतं शास्त्ररक्षणशिक्षणार्थं वेदवाङ्मयबोधनार्थं दिव्यसंस्कृतिपोषणार्थं भव्यभारतवैभवार्थं संस्कृतस्य तु सेवनार्पणदीक्षितोऽहं राष्ट्रसेवनकार्यमेतत् देवपूजनकार्यमेव संस्कृताय हि कार्यकरणं नित्यजीवनभागभूतं लोकसङ्ग्रहपुण्यकार्यम्
ससुबोधा विश्वमनोज्ञ ललितादित्यारमणीया अमृतवाणी संस्कृतभाषा नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकोकिलवाल्मीकि विरचिता रामायण रमणीयकथा अतीव सरला मधुरमञ्जुला नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना व्यासविरचिता गणेशलिखिता महाभारते पुण्यकथा कौरवपाण्डवसङ्ग्राममथिता नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कुरुक्षेत्रसमरङ्गनगीता विश्ववन्दिता भगवद्गीता अमृतमधुरा कर्मदीपिका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना कविकुलगुरुनवरसोन्मेषज ऋतुरघुकुमार कविता विक्रमशाकुन्तलमालविका नैव क्लिष्टा न च कठिना नैव क्लिष्टा न च कठिना दिदीप्या श्रेयां च सुन्दरतया गीतवन्तौ भवन्तौ इतोपि संस्कृते गायन्तां करघोषं दत्वा Didipya and Shreya both sang beautifully. Both of you must continue singing and additionally continue singing in Sanskrit. Let's give them a big round of applause. अधुना किञ्चित् प्रदर्शनविधिं परिवर्तयाम श्रीनिजमहोदयायाः वर्गात् छात्राः दीपन् नीरज हिरण्मयी पटिका अव्यान् आरव मोन्विता नामी रोहित रुचिर युवान् रोदनवृकः नाम एकं नाटकं प्रदर्श्यवन्तः. Now let's turn the mode of presentation a bit. Deepan, Neeraj, Hiranmay, Patika, Avyan, Arav, Monvita, Nami, Rohit, Richard, Yuvan from Srinija Mahodaya's class will perform a skit by the name of The Crying Wolf. Scene 1. It is morning. Father is sitting in a chair and reading a book. Priya comes up to him and says, सुप्रभातप्रिये अल्पाहारं कृतं किम्? आम्, क्षीरं धान्यं च खादितम्। अस्तु तर्हि अस्मिन् सप्ताहे अन्यगृहे मम कार्यम् अस्ति। भवती एव धेनुः कृत्वा वनं गच्छतु। अहम् अस्तु गच्छामि। अहं मम मित्रं गौरीम् आह्वयिष्यामि। वने तत्र सावधानेन भवतु। वने मृगाः व्याघ्राः च चरन्ति। सम्यक् आत्मानं धेनुः च रक्षणं करोतु। चिन्ता मास्तु ताता, अहं सर्वं समीचीनं करोमि। Scene 2. Priya walks into Gauri's home. हे गौरी, त्वं मया सह वनम् आगमिष्यसि किम्? वनं किम् अर्थम्? यतः मम पिता मां धेनुः वनं नेतुं कथितवान्। अस्तु, गच्छावः। Scene 3. Priya and Gauri go into the forest with the cows. The cows are grazing. Priya and Gauri sit on a tree and Priya says out loud, धेनवः सुखेन चरन्ति। अहं जामिता अस्मि। अहं किं करोमि गौरी? अस्माकं मित्राणि अपि तत्र कार्यं कुर्वन्ति। आहा,
एतत् करिष्यावः। आवम् आवयोः मित्राणि परिहसावः। हा हा, सम्यक् विचारः एव। Scene 4. Priya and Gauri see their friends working in the field and shout to them. भोः भोः शृणोति वा? मृगः आगच्छति, मम धेनुः मारयति। शीघ्रं शीघ्रम् आगच्छन्तु, अस्मान् रक्षन्तु। Scene 5. Friends see Priya and Gauri. अरे का आहवति? अहो सा प्रिया एव। प्रिया च गौरी च। मृगः आगतः इति वदति। आम्, चलन्तु साहाय्यं कुर्मः। एकं निमिषं प्रतीक्षामः, न निश्चितं के उद्घोषयति इति। भोः भोः शृणोति वा? मृगः आगच्छति, धेनुः मारयति। शीघ्रं शीघ्रम् आगच्छन्तु, अस्मान् रक्षन्तु। हे मोहनः, ते प्रिया गौरी च एव। चलन्तु चलन्तु, उभौ अपि स्वयमेव एकान्ते स्तः। शीघ्रं चलन्तु शीघ्रं चलन्तु। आम्, सर्वे धावामः। आम्, चलन्तु चलन्तु। Scene 6. Friends walk up to where Priya and Gauri are standing. अरे तत्र धेनवः एव, मृगः न दृश्यते। कुत्रापि नास्ति, केवलं धेनवः। हे प्रिये, हे गौरी, अस्मान् परिहासं कुरुतः किम्? सत्यमेव वदतु प्रिये। सत्यं वदतु, सत्यं वदतु। नास्ति मृगः, आवां विनोदं कुर्वन्तौ स्तः। आम्, सर्वे गच्छन्तु। प्रिये, गौरी, भवन्तौ वृषावादिनौ। हे गौरी, सर्वे जनाः कार्यरताः वा? आवां पुनः विनोदं करिष्यावः। आम्, उत्तमः विचारः प्रिये। भोः भोः, मृगः आगच्छति, धेनुः मारयति। आगच्छन्तु आगच्छन्तु, अस्मान् रक्षन्तु। अरे उभौ पुनः आह्वानं कुर्वतः। अहं चिन्तयामि असत्यं वदतः। इदानीं समयः नास्ति, चिन्तयतु। आगच्छन्तु शीघ्रम्। Scene 8. Friends run into Priya and Gauri. अत्र तु धेनवः एव, मृगः कुत्र अस्ति? आवां केवलं विनोदं कुर्वन्तौ आस्व। हे प्रिये, असत्यं मा वदतु। हे गौरी, त्वम् अपि असत्यं न वदतु। हे प्रिये, किमर्थं हसति? सर्वे चलन्तु। Scene 9. The third day, there is a wolf prowling in the house. Priya and Gauri now sound afraid and are nearly hurt. मृगः वस्तुतः आगतः, सर्वे आगच्छन्तु, अस्मान् रक्षन्तु। आम् आवां, सत्यम् एव वदवः, शीघ्रम् आगच्छन्तु। मा शृणोतु, असत्यं वदतः। अहम् उक्तवान्, प्रिया गौरी च असत्यम् एव वदतः। अस्तु, अहं मम कार्यं करोमि। अस्तु, अहं सत्यं वदामि, अहं सत्यं वदामि। मृगः अस्ति एव, धेनुः मारयति। यदि धेनुः म्रियन्ते तर्हि मम तातः कुपितः भवति। प्रिये, सत्यं वदति किम्? गौरी, सत्यं वदति किम्? किमर्थं विश्वासः कर्तव्यः? अहं किमर्थं? क्षम्यताम्। अबद्धं, क्षम्यताम् क्षम्यताम्। अस्तु, चलन्तु।
Scene 10. The friends go with sticks and chase away the wolf. Priya and Gauri look grateful but ashamed of their previous lives. प्रिये गौरी सत्यमेव वदतः। आम् अहं वचनं करोमि असत्यं न कदापि वदामि। आम् अहम् अपि वचनं करोमि असत्यं न कदापि वदामि। मम तातं कृपया मा वदतु। अस्तु हितामास्तु। एते अतिबालछात्राः वर्षद्वयाभ्याम् एव संस्कृतं पठन्तः सन्ति, परन्तु ते अतिसम्यक् नाटकं प्रदर्शितवन्तः। अत्युत्तमं, करघोषं कृपया। These very young students have been learning Sanskritam for only 2 years, and yet they presented a beautiful skit. Superb! Big round of applause, please. अग्रे सतीशः महोदयस्य वर्गात् ऋभवः एकां कथां वर्णयति। ऋभवः भारतदेशे वसति, परन्तु सः दूरपठनरूपे अस्माकं वर्गे पठन् अस्ति। सः तस्य कथावर्णनं चलनचित्रमुद्रणं कृतवान्, तदेव वयं पश्यामः। Next, Ribhav will narrate a story in Sanskritam. Ribhav lives in India but comes online to learn Sanskritam. He has recorded his narration as a video. We will watch that. नमः सर्वेभ्यः। मम नाम ऋभवः। अहम् अपि एकां कथां प्रदर्शयामि च वर्णयामि। कथायाः नाम केतक्याः पतनम्। एकदा भगवतः विष्णोः ब्रह्मणः च मध्ये आवयोः कतर श्रेष्ठः इत्यस्मिन् विषये विवादः सञ्जातः। तदा भगवान् शिवः ज्योतिरूपेण तत्र आविर्भूत्। तस्य रूपस्य आदिः अन्त्यं वा न दृश्यते स्म, परं तत् सर्वत्र अपि व्याप्तम् आसीत्। अतः तादृशरूपस्य शिवस्य आदिः अन्त्यं वा अस्ति किम् इति संशयः भवति स्म। ततः विष्णोः ब्रह्मा च निश्चयं कृतवन्तौ यत् यः शिवस्य एतादृशरूपस्य आदिम् अन्त्यं वा द्रष्टुं शक्तः भवति स एव श्रेष्ठः इति। अतः उभौ अपि तद्दर्शनाय भगवान् विष्णुः सूकररूपेण गत्वा भूमौ शिवस्य पादौ अन्वेष्टुं प्रयत्नं कृतवान्, परं सः महता प्रयत्नेन अपि तौ अन्वेष्टुम् अशक्तः अभवत्। अन्ते च सः निराशः संप्रतिनिवृत्तः। अत्रान्तरे चतुर्मुखः ब्रह्मा हंसरूपेण उपरि गत्वा शिरोभक्तवान्, किन्तु सः उपरि गत्वा अपि शिवस्य शिरः द्रष्टुम् असमर्थः जातः। सोऽपि निराशतया ततः प्रतिनिवर्तमानः आसीत्। तत्समये सः मार्गे केतकीं दृष्टवान्। सा भूमिं प्रति आगच्छन्ती आसीत्। तया सह मिलित्वा ब्रह्मा एकां योजनां चिन्तितवान्। विष्णोः समीपम् आगतवन्तौ ब्रह्मा विष्णुम् उक्तवान्, भगवन्, मया तस्य ज्योतिरूपस्य आरम्भः दृष्टः। अत्र केतकी एवा प्रमाणम् इति। परन्तु विष्णुः
तस्य वचने न विश्वसितवान्। सः केतकीमेव पृष्टवान्, ब्रह्मा यत् उक्तवान् तत् सत्यं किम् इति। तदा केतकी सत्यमेव इति प्रत्यवदत्। केतक्याः असत्यवचनेन शिवः कुपितः अभवत्। सः उग्रदृष्ट्या ताम् अपश्यत्, ततः तां शप्तवान् अपि यत् इतः परं मम पूजायाम् उपयोगः न भविष्यति। अतः एवा तदा प्रवृत्ति शिवस्य पूजार्थम् केतकी नोपयुज्यते। कथा सम्पूर्णा। नीतिः असत्यं मा वदेत्। धन्यवादः। एतां कथाम् अपि वयं जानीम एव। सम्यक् वर्णनं विभव भवान् समीचीनतया कथां पठितवान्। करघोषं कुर्याम। Even this story we would have probably heard before. You did a great job, Vibhav. Let's give another big round of applause. अधुना शोभा महोदयायाः वर्गात् छात्राः यक्षप्रश्नाः नाम एकं नाटकं प्रदर्शयन्ति. Now Naveen, Diksha, Surabhi, Samya and Rohan from Shobha Mahodaya's class will enact a skit titled Yaksha Prashnaha, which means Yaksha's question. यक्ष प्रश्न हिंदू महाकाव्ये महाभारते युधिष्ठिरः यक्षयोः प्रश्नोत्तर संवादनस्य कथा अस्ति। पाण्डवानां 12 वर्षस्य निर्वासनस्य वने समाप्तिः भवति इति कथा स्थापिता अस्ति। वने स्थित्वा एकदा ब्राह्मणः पाण्डवानां सहायार्थम् आगतः। अहो युधिष्ठिर, मम सहायं कुरु। प्रतिदिनं वयं यज्ञं कुर्मः। मृगः मम यज्ञसामग्रीम् अपहृत्य गभीरं वने पलायितवान्। कृपया मृगस्य वेषणार्थं सहायं कर्तुं शक्नोति वा? अहो विद्वान्, मृगान् अन्वेष्टुं भवतः सहायं कुर्मः। अहं श्रान्तः अस्मि। किं वयं विश्रामं कर्तुं शक्नुमः? अहं प्रातः अस्माकं जलस्य आवश्यकता अस्ति। अहं पूर्वं कदापि एतादृशं न अनुभूतवान्। अस्माकं तृष्णां शान्तयितुं गालनजलस्य आवश्यकता वर्तते। अहो सहदेव नकुलौ, भवतौ गत्वा पश्यतु यत् किमपि जलं प्राप्य च अस्माकं कृते पुनः आनयतु वा। अत्र पश्यन्तु। ते स्फाटिक निर्मलजलेन पूर्णं स्फुरात् नीलवर्णीयां सरोवरं पश्यन्ति। मत्स्य च हंसः सरसि सुखेन तरन्ति। बालकं निर्वर्तयतु। इदं मम जलं। मननहस्तं जले मा स्थापयतु। यदि भवन्तः किञ्चित् पिबतुम् इच्छन्ति तर्हि मम प्रश्नानाम् उत्तरं दातव्यम्। मम क्षमयाचना। प्रातः नकुलः च सहदेव अद्यापि न आगतः। अहं चिन्तितः अस्मि। अस्मभिः अन्वेषणदलं प्रेषयितव्यम्। किमर्थं न गच्छसि तान् अन्वेष्टुं? तान् अन्विष्य अस्मान् किञ्चित् जलं पुनः आनयन्तु।
अर्जुनः तन्मृतन् प्राप्य तेषां सहायार्थं द्वारयति। अहो मम प्रिय भ्रातरः भवतः किं चितां नहि एतत् मम जलम् भवतः किमपि ग्रहीतुं पूर्वं मम प्रश्नानाम् उत्तरं दातव्यम्। त्वय मम भ्रातरः हता अहं त्वां न श्रोष्यामि। ते कुत्र गतः? कथं ते अद्यापि न आगतः? अहं गत्वा तान् आविश्य अस्मान् किञ्चित् जलम् आनयिष्यामि। मा चिन्ता भ्राता, ते सुरक्षितहस्ते सन्ति। अहो न, भवतः किं चितम्? अहं गत्वा गृह्णामि यत् त्वया एतत् कृतवान्। अहं प्रतिज्ञामि। केन एतत् कृतं? त्वम् अधः गमिष्यासि। अहं त्वं वदामि। ओम त्वं मां मारयितुं न शक्नोषि। अहं यथाशक्ति प्रयत्नं करिष्यामि। अहं त्वं प्राप्तं गच्छामि। त्वया जलं विषं कृतं किं न? ज्ञातवान् यत् किमपि घटितम् इति। मम प्रिय भ्रातारः, भवतः किं जातम्? ते मां न शृण्वन् कर्मविधिकं दत्तवन्तः। ते किं दुष्कृतं कृतवन्तः? ते मम प्रश्नानाम् उत्तरं न दत्त्वा मम जलं पिबन्ति स्म। मम आचार्यैः दातं सर्वं ज्ञानेन भवतः प्रश्नानाम् उत्तरं ददामि। लोके किं बहुमूल्यं वस्तु अस्ति? मातुः प्रेम। कः उत्तमः पारितोषिकः प्राप्तुं शक्यते? सुस्वास्थ्यं। जगति का तृप्तिकारकः पुरुषः? ऋणमुक्तव्यक्तिः। सर्वसम्पदं किं बहुमूल्यम्? ज्ञानं सर्वेभ्यः बहुमूल्यं सम्पत्तिः। वायुतः किं द्रुततरं भवति? अस्माकं विचारः। मनुष्यस्य परममित्रं किम्? क्षमा। एतत् प्रश्नोत्तरं प्रचलति स्म। अन्ते यक्षः एकम् अन्तिमं प्रश्नं पृष्टवान्। अहं भवतः एकं भ्रातरं प्रतिदातुं शक्नोमि। भवतः कस्य चायनं कुर्वन्ति? अहं नकुलः जीवितः भवतु इति इच्छामि। नकुलः किमर्थं? भीमः भवतः प्रियः भ्राता अस्ति। युद्धे विजयं प्राप्तुं भवतः अर्जुनस्य आवश्यकता अस्ति। भो, मम पितुः द्वौ भार्यौ आस्ताम्। अहं कुन्त्याः पुत्रः च नकुलः मन्त्रीपुत्रः। मम पिता स्वपत्न्योः एकं पुत्रं जीवितुम् इच्छति स्म। अतीव बुद्धिमान्। मम सर्वेषां प्रश्नानाम् उत्तरं त्वया परमधर्मेण दातवान्। अतः एव सर्वान् भ्रातरं प्रदास्यामि। तिष्ठु, यदि त्वं यक्षः आस्याः तर्हि त्वम् अस्मान् पुनः जीवितं कर्तुं न शक्नोषि। अतः भवन्तः वस्तुतः के सन्ति? अहं धर्मराजः। अहं
तत्वतः गर्वतः अस्मि युधिष्ठिरः। पुत्रस्वेन अहं त्वं परीक्षितुम् आगतः त्वम् उद्यानवर्णैः उत्तीर्णः अभवन्। धर्मराजः आशीर्वादं ददाति यद्धर्म पाण्डवानां रक्षाणां करिष्यति तेषां निर्वसनकले कुपितं न परिचिनोति। तेविदं कृत्वा स्वकुटीरां प्रति गतवन्तः। छात्राः सम्यक् नटितवन्तः खलु? अत्युत्तमं नाटकं। करघोषं कृपया। They performed really well, didn't they? Amazing skit and performance. One more round of applause, please. दिनोत्सव अन्तिमे स्मः। अधुना स्वामिनः विवेकानन्दस्य जीवनात् तारकः एकां प्रवर्तमानां घटनां विवृणुते। We are at the end of today's program. Tarak will expound on a real-life incident from Swami Vivekananda's life. Om Shri Gurubhyo Namaha. Vayam idanim Swaminah Vivekanandasya विषये एकां कथां विवृणुमहे। श्री विवेकानंद स्वामिनः अमेरिका देशे सनातन धर्मस्य बोधनार्थं प्रचारयितुं च सर्वधर्म सम्मेलने प्रवचनं कृतवान्। तदनन्तरं स्वामिनः प्रसिद्धता सर्वत्र प्रसृता। अमेरिका देशस्य विविधेषु राज्येषु तस्य भाषणस्य आयोजनम् अभिभवृतम्। तस्य उपदेशवचनानि श्रोतुं जनाः सम्मर्दाः उपस्थिताः अभवन्। भौतिकवादीनां मनसि अपि स्वामिनः विषये सन्देहः आसीत्। कदाचित् भाषण अवसरे स्वामिनः अवदत्, यः तत्त्वसाक्षात्कारं प्राप्तवान् स्यात् सः बाह्यस्थितिविषये आस्थारहितः भवति। या कापि स्थितिः तं न विचालयति इति। स्वामिनः एतस्मिन् वचने श्रोतारः विश्वासं न प्राप्तवन्तः। ते निर्णीतवन्तः यत् एतस्य परीक्षा करणीया इति। कदाचित् ते एव जनाः स्वामिनः भाषणम् आयोजितवन्तः। भाषणार्थं काष्ठमयी वेदिकां ते सज्जीकृतवन्तः। सा वेदिका उन्नता आसीत्। तस्याः अधः अपि रिक्ता आसीत्। तस्याः उपरि आसनादिकम् अपि संस्थापितं। यदा समयं भाषणम् आरब्धम्। स्वामिनः शैल्यः स्फूर्तिदायी भूत्वा भाषणम् अनुवर्तितवान्। सः भाषणे पूर्णतः लीनः जातः। किन्तु तदा महान् स्फोटशब्दः श्रुतः। सभान् परितः द्वित्रेषु स्थलेषु स्फोटनं दृष्टं। वेदिकायाः अधः अपि स्फोटनशब्दः श्रुतः। एतस्मात् श्रोतारः अस्वस्थचित्ताः जाताः। किन्तु स्वामिनः तु यथा पूर्वं तथा एव भाषणे मग्नः आसीत्। अल्पे एव काले सभायां शान्तता दृष्टा। भाषणकार्यक्रमः अपि तस्मात् निर्विघ्नतया समाप्तः अभवत्। भाषण अवसरे स्वामिनः मुखे चिन्ताभीतिः च न दृष्ट्वा एव स्वामिनः मुखं समाधानं गाम्भीर्यं च दृष्ट्वा आयोजिताः इतरान् विस्मिताः अभवन्। कार्यक्रमसमाप्ते अनन्तरं ते स्वामिनं विवेकानन्दं प्रणम्य एवम् उक्तवन्तः, भवतः परीक्षणाय अस्माभिः स्फोटनादिकं कारितम्।
ते उक्तवन्तः भवान् तु स्थितप्रज्ञः इव आसीतेव। ते उक्तवन्तः भवन्तः कथने आचरणे च समानता एव दृश्यते। ते उक्तवन्तः अद्य अस्माभिः वास्तविकसाधोः दर्शनं प्राप्तम् इति उक्त्वा क्षमां याचितवन्तः। आयोजकानां शब्दानां श्रुत्वा अपि स्वामिनः विवेकानन्दस्य मुखे यः मन्दहासः सर्वदा विलसति स्म सः एव मन्दहासः तदापि तत्र आसीत्। तदेव स्थितप्रज्ञस्य लक्षणम्। एषा कथा श्रीस्वामिनः विवेकानन्दस्य जीवनचरितात् स्वीकृतम्। एतस्याः कथायाः सारं चापि स्वामिनः विवेकानन्दस्य स्थितिं भवन्तः अवगतवन्तः इति मन्यामहे। अवकाशाय धन्यवादः। तारक, भवान् स्वामिनः विवेकानन्दस्य विषये सम्यक् विवृणीतवान्। अत्युत्तमं। करघोषं कृपया। Tarak, you did a great job narrating that story from Swami Vivekananda's life. Great job. Big round of applause, please. अस्तु, सर्वेभ्यो नमः। सर्वाणि प्रदर्शनानि सम्पूर्णानि इदानीं। भवन्तः प्रदर्शनानि दृष्ट्वा सन्तुष्टाः सन्ति इति मन्यामहे। छात्राः अत्युत्तमरीत्या तेषाम् उत्साहं संस्कृतज्ञानं च प्रदर्शितवन्तः। तेषां कृते अनेके धन्यवादाः। उच्चैः दीर्घकरघोषं कुर्याम्। अपि च तेषां मातृपितॄणां कृतेपि अस्माकं धन्यवादाः, यतः ते एव छात्रान् संस्कृतपठनाय प्रेरितवन्तः। तेभ्यः अस्माकम् अभिनन्दनानि च। पुनः उच्चैः दीर्घकरघोषं कृपया। चन्द्रकला महोदये अपि अस्माकं धन्यवादाः। एतत् HCC प्रकोष्ठम् अस्मभ्यं भागं दत्तवती। कृपया करघोषम्। क्षिणिताय अपि अनेके धन्यवादाः। सः यान्त्रिकतान्त्रिकविषये स्वयमेव दिनोत्सवकार्यं स्वीकृत्य साहाय्यं कृतवान्। करघोषं कृपया। ये छात्राः MC रूपे कार्यक्रमान् प्रणीतवन्तः, विविक्ता, तारक, सहाना, तेभ्यः अपि अनेके धन्यवादाः। लावण्या चन्द्रमौली महोदये अपि अनेके धन्यवादाः। छात्राः यानि गीतानि अद्य गीतवन्तः तानि सर्वाणि सा एव पूर्वं पाठितवती आसीत्। करघोषं कृपया। सुजाता रोहितस्य माता, तस्यै अपि अनेके धन्यवादाः। सा एव धेनुः वृक्षान् गृहं च स्थूलकागदरूपैः कृतवती। अनेके धन्यवादाः। आशीषः विजयः महोदयाभ्याम् अपि अनेके धन्यवादाः। तौ दक्षिणरूपया शुल्कान् अस्मदर्थे सर्वदा सङ्गृह्णतः। करघोषं कृपया। मम सह शिक्षिकाभ्यः शोभा, ज्योति, श्रीनिजा महोदयाभ्यः अपि अनेके धन्यवादाः।
एतत् दिनोत्सवार्थे ताः अनेकान् कार्यान् सम्यक् रीत्या प्रचालितवत्यः अल्पाहारपाकमपि कृतवत्यः धन्यवादाः इतोपि प्रत्यक्ष अप्रत्यक्ष रूपैः ये जनाः साहाय्यं कृतवन्तः तेभ्यः अपि अनेके धन्यवादाः सर्वेषां शुभ ग्रीष्मकाल विश्रामं भवतु इति आशास्महे इदानीं कर्तुराज्ञया प्राप्यते फलम् इति आर्षवाक् भगवतः कृपया एव सर्वं प्रचलति अतः भगवन्तं नमस्कृत्य अन्तिमश्लोकम् उक्त्वा अस्माकं वार्षिकदिनोत्सवं सम्पूरयामः सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्ति शान्ति शान्तिः हरिः ॐ तत्सत् श्रीगुरुभ्यो नमः हरिः ॐ